नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वसि तमेव केनं कर्तासि तमेव केनं धर्तासि तमेव केनं हर्तासि तमेव सर्वं कर्तं ब्रह्मासि तौ साक्षात् आत्मासि इत्थम् तौ वचने सत्यौ वचने अवतं माम अवतारम् अवशोतारम् अवदातारम् अवदातारम् अवारुचानुवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरात्तात् अवदक्षिणात्तात् अवचोद्वातात् मादरादात् सर्वतो मा भाई भाई समन्तात् नवान्वयस्तै चिन्मः तमानन्दमयसुरं ब्रह्ममयः तौ सच्चिदानन्दावितियोऽसि तं प्रत्यक्षं ब्रह्मासि नयनानमयो विज्ञानमयोऽसि सर्वै जगदं तत्त्वजाते सर्वै जगदं तत्त्वतिष्ठति सर्वै जगदं त्वेलेमेषति सर्वै जगदं त्वेप्रत्येति तं भूमिरापो नलो नीलो नमः तै चत्वारि पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारासितोऽसि नित्यं तं शक्तित्रयात्मका तै योगिनो दायन्ति नित्यं तं ब्रह्मास्तौ विष्णुस्तौ रुद्रस्तैन्द्रस्तै अग्निस्तौ वायुस्तौ सूर्यस्तै चन्द्रमास्तं ब्रह्मपूर्वस्वरं घनादिपूर्वं चाय वर्णादिस्तानन्तरम् अनुस्वार पर्तरः अर्धेन्दुस्तं तारेण रुद्रम् एतदमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुक्तरूपं नादसन्नानौ संहिता सन्धि शेषा गणेश विद्यागणगुरुषि निःश्रुत गायत्री छन्दः गणपतिर्देवता ॐ गण गणपते नमः एकदन्ताय विद्महे वक्ररुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुरस्तं पाशमङ्कुशधारिणीं रजै चवर्णौस्ते बिभ्राणंशगन्वजं रक्तरम्भोदरौ शूर्पकर्णगौ रक्तवासजौ रक्तगन्धानुलिप्तं गौ रक्तपुष्पै सुपूजितं भक्तानुकम्पिनन्दे वै जगत्कारणमच्युतम् आविर्भूते शिष्यादौ प्रभूते पुरुषात्परम् एवं दान्त्यो नित्यं स योगि योगिनो वरः नमो ग्राधपते नमो गणपते नमो प्रमथते नमस्ते अस्तु लम्बोदरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवर्धमूर्ते